नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्य जगन्नाथाय ते नमः। जगन्नाथ बलभद्र सुभद्रा देवीचक्ररूपिणे दारु ब्रह्मस्वरूपाय चतुर्धामूर्तये नमः। नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थं सर्वालङ्कारयुक्तं नवघनरुचिरं संयुक्तचाग्रजेनं भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्दुवन्द्यं वेदानां सारमीशं स्वजनपरिवृतः दारु ब्रह्म स्मरामि। ॐ जानामि धर्मं न च मे निवृत्तिं, जानामि धर्मं न च मे प्रवृत्तिं, त्वया हृषीकेश हृदि स्थितेन यथा निजोक्तस्मि तथा करोमि।